श्रीधर्मराज कृतं पुरुषोत्तम स्तोत्रम्। धर्मराज उवाच नमस्ते भगवन् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभुं विश्वेश्वरमजं विष्णुं सर्वज्ञम् अपराजितं नीलोत्पलदलश्यामं पुण्डरीकनिभेक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्धातारमव्ययं सर्वलोकविधातारं सर्वलोकसुखावहं पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परावराणां स्रष्टारं लोकनाथं जगद्गुरुं श्रीवत्सोरस्करसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं हारकेयूरसंयुक्तं मुकुटाराङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थं अचलं सूक्ष्मं ज्योतिरूपं सनातनं भावाभावविनिर्मुक्तं व्यापिनं प्रकृतेः परं नमस्यामि जगन्नाथम् ईश्वरं सुखदं प्रभुम् अनन्तं पुण्डरीकाक्षं भक्तानुग्रहकारकं भवबन्धविनाशाय नमामि पुरुषोत्तमं भक्ताभीष्टप्रदातारं दयानिधिमनोत्तमं संसारार्णवतारं तं वन्दे विष्णुं सनातनं यस्य स्मरणमात्रेण पापसङ्घः प्रणश्यति शान्तिर्भवति लोकेषु तं वन्दे गरुडध्वजं लक्ष्मीकान्तं जगन्नाथं राधिकारमणं हरिम् आनन्दरूपिणं देवं नमामि मधुसूदनं पुरुषोत्तममासेतो स्तोत्रमेतत् पठेन्नरः धर्मार्थकाममोक्षाश्च लभन्ते नात्र संशयः इदं पुण्यतमं स्तोत्रं धर्मराजेन भाषितं यः शृणोति सदा भक्त्या विष्णुलोकं स गच्छति। धर्मराज उवाच नमस्ते भगवन् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभुं विश्वेश्वरमजं विष्णुं सर्वज्ञम् अपराजितं नीलोत्पलदलश्यामं पुण्डरीकनिभेक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्धातारमव्ययं सर्वलोकविधातारं सर्वलोकसुखावहं पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परावराणां स्रष्टारं लोकनाथं जगद्गुरुं श्रीवत्सोरस्करसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं हारकेयूरसंयुक्तं मुकुटाराङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं
कूटस्थं वचलं सूक्ष्मं ज्योतिरूपं सनातनं भावाभावविनिर्मुक्तं व्यापिनं प्रकृतेः परं नमस्यामि जगन्नाथम् ईश्वरं सुखदं प्रभुम् अनन्तं पुण्डरीकाक्षं भक्तानुग्रहकारकं भवबन्धविनाशाय नमामि पुरुषोत्तमं भक्ताभीष्टप्रदातारं दयानिधिमनोत्तमं संसारार्णवतारं तं वन्दे विष्णुं सनातनं यस्य स्मरणमात्रेण पापसङ्घः प्रणश्यति शान्तिर्भवति लोकेषु तं वन्दे गरुडध्वजं लक्ष्मीकान्तं जगन्नाथं राधिकारमणं हरिम् आनन्दरूपिणं देवं नमामि मधुसूदनं पुरुषोत्तममासेतो स्तोत्रमेतत् पठेन्नरः धर्मार्थकाममोक्षाश्च लभन्ते नात्र संशयः इदं पुण्यतमं स्तोत्रं धर्मराजेन भाषितं यः शृणोति सदा भक्त्या विष्णुलोकं स गच्छति। धर्मराज उवाच नमस्ते भगवन् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभुं विश्वेश्वरमजं विष्णुं सर्वज्ञम् अपराजितं नीलोत्पलदलश्यामं पुण्डरीकनिभेक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्धातारमव्ययं सर्वलोकविधातारं सर्वलोकसुखावहं पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परावराणां स्रष्टारं लोकनाथं जगद्गुरुं श्रीवत्सोरस्करसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं हारकेयूरसंयुक्तं मुकुटाराङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थं वचलं सूक्ष्मं ज्योतिरूपं सनातनं भावाभावविनिर्मुक्तं व्यापिनं प्रकृतेः परं नमस्यामि जगन्नाथम् ईश्वरं सुखदं प्रभुम् अनन्तं पुण्डरीकाक्षं भक्तानुग्रहकारकं भवबन्धविनाशाय नमामि पुरुषोत्तमं भक्ताभीष्टप्रदातारं दयानिधिमनोत्तमं संसारार्णवतारं तं वन्दे विष्णुं सनातनं यस्य स्मरणमात्रेण पापसङ्घः प्रणश्यति शान्तिर्भवति लोकेषु तं वन्दे गरुडध्वजं लक्ष्मीकान्तं जगन्नाथं राधिकारमणं हरिम् आनन्दरूपिणं देवं नमामि मधुसूदनं पुरुषोत्तममासेतो स्तोत्रमेतत् पठेन्नरः धर्मार्थकाममोक्षाश्च लभन्ते नात्र संशयः इदं पुण्यतमं स्तोत्रं
धर्मराजेन भाषितं यः शृणोति सदा भक्त्या विष्णुलोकं स गच्छति। धर्मराज उवाच नमस्ते भगवन् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभुं विश्वेश्वरमजं विष्णुं सर्वज्ञम् अपराजितं नीलोत्पलदलश्यामं पुण्डरीकनिभेक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्धातारमव्ययं सर्वलोकविधातारं सर्वलोकसुखावहं पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परावराणां स्रष्टारं लोकनाथं जगद्गुरुं श्रीवत्सोरस्करसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं हारकेयूरसंयुक्तं मुकुटाराङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थं वचलं सूक्ष्मं ज्योतिरूपं सनातनं भावाभावविनिर्मुक्तं व्यापिनं प्रकृतेः परं नमस्यामि जगन्नाथम् ईश्वरं सुखदं प्रभुम् अनन्तं पुण्डरीकाक्षं भक्तानुग्रहकारकं भवबन्धविनाशाय नमामि पुरुषोत्तमं भक्ताभीष्टप्रदातारं दयानिधिमनोत्तमं संसारार्णवतारं तं वन्दे विष्णुं सनातनं यस्य स्मरणमात्रेण पापसङ्घः प्रणश्यति शान्तिर्भवति लोकेषु तं वन्दे गरुडध्वजं लक्ष्मीकान्तं जगन्नाथं राधिकारमणं हरिम् आनन्दरूपिणं देवं नमामि मधुसूदनं पुरुषोत्तममासेतो स्तोत्रमेतत् पठेन्नरः धर्मार्थकाममोक्षाश्च लभन्ते नात्र संशयः इदं पुण्यतमं स्तोत्रं धर्मराजेन भाषितं यः शृणोति सदा भक्त्या विष्णुलोकं स गच्छति। धर्मराज उवाच नमस्ते भगवन् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभुं विश्वेश्वरमजं विष्णुं सर्वज्ञम् अपराजितं नीलोत्पलदलश्यामं पुण्डरीकनिभेक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्धातारमव्ययं सर्वलोकविधातारं सर्वलोकसुखावहं पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परावराणां स्रष्टारं लोकनाथं जगद्गुरुं श्रीवत्सोरस्करसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं हारकेयूरसंयुक्तं मुकुटाराङ्गदधारिणं
सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थं वचलं सूक्ष्मं ज्योतिरूपं सनातनं भावाभावविनिर्मुक्तं व्यापिनं प्रकृतेः परं नमस्यामि जगन्नाथम् ईश्वरं सुखदं प्रभुम् अनन्तं पुण्डरीकाक्षं भक्तानुग्रहकारकं भवबन्धविनाशाय नमामि पुरुषोत्तमं भक्ताभीष्टप्रदातारं दयानिधिमनोत्तमं संसारार्णवतारं तं वन्दे विष्णुं सनातनं यस्य स्मरणमात्रेण पापसङ्घः प्रणश्यति शान्तिर्भवति लोकेषु तं वन्दे गरुडध्वजं लक्ष्मीकान्तं जगन्नाथं राधिकारमणं हरिम् आनन्दरूपिणं देवं नमामि मधुसूदनं पुरुषोत्तममासेतो स्तोत्रमेतत् पठेन्नरः धर्मार्थकाममोक्षाश्च लभन्ते नात्र संशयः इदं पुण्यतमं स्तोत्रं धर्मराजेन भाषितं यः शृणोति सदा भक्त्या विष्णुलोकं स गच्छति। धर्मराज उवाच नमस्ते भगवन् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभुं विश्वेश्वरमजं विष्णुं सर्वज्ञम् अपराजितं नीलोत्पलदलश्यामं पुण्डरीकनिभेक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्धातारमव्ययं सर्वलोकविधातारं सर्वलोकसुखावहं पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परावराणां स्रष्टारं लोकनाथं जगद्गुरुं श्रीवत्सोरस्करसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं हारकेयूरसंयुक्तं मुकुटाराङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थं वचलं सूक्ष्मं ज्योतिरूपं सनातनं भावाभावविनिर्मुक्तं व्यापिनं प्रकृतेः परं नमस्यामि जगन्नाथम् ईश्वरं सुखदं प्रभुम् अनन्तं पुण्डरीकाक्षं भक्तानुग्रहकारकं भवबन्धविनाशाय नमामि पुरुषोत्तमं भक्ताभीष्टप्रदातारं दयानिधिमनोत्तमं संसारार्णवतारं तं वन्दे विष्णुं सनातनं यस्य स्मरणमात्रेण पापसङ्घः प्रणश्यति शान्तिर्भवति लोकेषु तं वन्दे गरुडध्वजं लक्ष्मीकान्तं जगन्नाथं राधिकारमणं हरिम् आनन्दरूपिणं देवं नमामि मधुसूदनं पुरुषोत्तममासेतो स्तोत्रमेतत् पठेन्नरः धर्मार्थकाममोक्षाश्च लभन्ते नात्र संशयः
इदं पुण्यतमं स्तोत्रं धर्मराजेन भाषितं यः शृणोति सदा भक्त्या विष्णुलोकं स गच्छति। धर्मराज उवाच नमस्ते भगवन् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभुं विश्वेश्वरमजं विष्णुं सर्वज्ञम् अपराजितं नीलोत्पलदलश्यामं पुण्डरीकनिभेक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्धातारमव्ययं सर्वलोकविधातारं सर्वलोकसुखावहं पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परावराणां स्रष्टारं लोकनाथं जगद्गुरुं श्रीवत्सोरस्करसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं हारकेयूरसंयुक्तं मुकुटाराङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थं अचलं सूक्ष्मं ज्योतिरूपं सनातनं भावाभावविनिर्मुक्तं व्यापिनं प्रकृतेः परं नमस्यामि जगन्नाथम् ईश्वरं सुखदं प्रभुम् अनन्तं पुण्डरीकाक्षं भक्तानुग्रहकारकं भवबन्धविनाशाय नमामि पुरुषोत्तमं भक्ताभीष्टप्रदातारं दयानिधिमनोत्तमं संसारार्णवतारं तं वन्दे विष्णुं सनातनं यस्य स्मरणमात्रेण पापसङ्घः प्रणश्यति शान्तिर्भवति लोकेषु तं वन्दे गरुडध्वजं लक्ष्मीकान्तं जगन्नाथं राधिकारमणं हरिम् आनन्दरूपिणं देवं नमामि मधुसूदनं पुरुषोत्तममासेतो स्तोत्रमेतत् पठेन्नरः धर्मार्थकाममोक्षाश्च लभन्ते नात्र संशयः। इदं पुण्यतमं स्तोत्रं धर्मराजेन भाषितं यः शृणोति सदा भक्त्या विष्णुलोकं स गच्छति। धर्मराज उवाच नमस्ते भगवन् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभुं विश्वेश्वरमजं विष्णुं सर्वज्ञम् अपराजितं नीलोत्पलदलश्यामं पुण्डरीकनिभेक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्धातारमव्ययं सर्वलोकविधातारं सर्वलोकसुखावहं पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परावराणां स्रष्टारं लोकनाथं जगद्गुरुं श्रीवत्सोरस्करसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं हारकेयूरसंयुक्तं
मुकुटाराङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थं वचलं सूक्ष्मं ज्योतिरूपं सनातनं भावाभावविनिर्मुक्तं व्यापिनं प्रकृतेः परं नमस्यामि जगन्नाथम् ईश्वरं सुखदं प्रभुम् अनन्तं पुण्डरीकाक्षं भक्तानुग्रहकारकं भवबन्धविनाशाय नमामि पुरुषोत्तमं भक्ताभीष्टप्रदातारं दयानिधिमनोत्तमं संसारार्णवतारं तं वन्दे विष्णुं सनातनं यस्य स्मरणमात्रेण पापसङ्घः प्रणश्यति शान्तिर्भवति लोकेषु तं वन्दे गरुडध्वजं लक्ष्मीकान्तं जगन्नाथं राधिकारमणं हरिम् आनन्दरूपिणं देवं नमामि मधुसूदनं पुरुषोत्तममासेतो स्तोत्रमेतत् पठेन्नरः धर्मार्थकाममोक्षाश्च लभन्ते नात्र संशयः इदं पुण्यतमं स्तोत्रं धर्मराजेन भाषितं यः शृणोति सदा भक्त्या विष्णुलोकं स गच्छति। धर्मराज उवाच नमस्ते भगवन् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभुं विश्वेश्वरमजं विष्णुं सर्वज्ञम् अपराजितं नीलोत्पलदलश्यामं पुण्डरीकनिभेक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्धातारमव्ययं सर्वलोकविधातारं सर्वलोकसुखावहं पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परावराणां स्रष्टारं लोकनाथं जगद्गुरुं श्रीवत्सोरस्करसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं हारकेयूरसंयुक्तं मुकुटाराङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थं वचलं सूक्ष्मं ज्योतिरूपं सनातनं भावाभावविनिर्मुक्तं व्यापिनं प्रकृतेः परं नमस्यामि जगन्नाथम् ईश्वरं सुखदं प्रभुम् अनन्तं पुण्डरीकाक्षं भक्तानुग्रहकारकं भवबन्धविनाशाय नमामि पुरुषोत्तमं भक्ताभीष्टप्रदातारं दयानिधिमनोत्तमं संसारार्णवतारं तं वन्दे विष्णुं सनातनं यस्य स्मरणमात्रेण पापसङ्घः प्रणश्यति शान्तिर्भवति लोकेषु तं वन्दे गरुडध्वजं लक्ष्मीकान्तं जगन्नाथं राधिकारमणं हरिम् आनन्दरूपिणं देवं नमामि मधुसूदनं पुरुषोत्तममासेतो स्तोत्रमेतत् पठेन्नरः धर्मार्थकाममोक्षाश्च
लभन्ते नात्र संशयः इदं पुण्यतमं स्तोत्रं धर्मराजेन भाषितं यः शृणोति सदा भक्त्या विष्णुलोकं स गच्छति। धर्मराज उवाच नमस्ते भगवन् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभुं विश्वेश्वरमजं विष्णुं सर्वज्ञम् अपराजितं नीलोत्पलदलश्यामं पुण्डरीकनिभेक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्धातारमव्ययं सर्वलोकविधातारं सर्वलोकसुखावहं पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परावराणां स्रष्टारं लोकनाथं जगद्गुरुं श्रीवत्सोरस्करसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं हारकेयूरसंयुक्तं मुकुटाराङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थं अचलं सूक्ष्मं ज्योतिरूपं सनातनं भावाभावविनिर्मुक्तं व्यापिनं प्रकृतेः परं नमस्यामि जगन्नाथम् ईश्वरं सुखदं प्रभुम् अनन्तं पुण्डरीकाक्षं भक्तानुग्रहकारकं भवबन्धविनाशाय नमामि पुरुषोत्तमं भक्ताभीष्टप्रदातारं दयानिधिमनोत्तमं संसारार्णवतारं तं वन्दे विष्णुं सनातनं यस्य स्मरणमात्रेण पापसङ्घः प्रणश्यति शान्तिर्भवति लोकेषु तं वन्दे गरुडध्वजं लक्ष्मीकान्तं जगन्नाथं राधिकारमणं हरिम् आनन्दरूपिणं देवं नमामि मधुसूदनं पुरुषोत्तममासेतु स्तोत्रमेतत् पठेन्नरः धर्मार्थकाममोक्षाश्च लभन्ते नात्र संशयः इदं पुण्यतमं स्तोत्रं धर्मराजेन भाषितं यः शृणोति सदा भक्त्या विष्णुलोकं स गच्छति। धर्मराज उवाच नमस्ते भगवन् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभुं विश्वेश्वरमजं विष्णुं सर्वज्ञम् अपराजितं नीलोत्पलदलश्यामं पुण्डरीकनिभेक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्धातारमव्ययं सर्वलोकविधातारं सर्वलोकसुखावहं पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परावराणां स्रष्टारं लोकनाथं जगद्गुरुं श्रीवत्सोरस्करसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं
हारकेयूरसंयुक्तं मुकुटाराङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थं वचलं सूक्ष्मं ज्योतिरूपं सनातनं भावाभावविनिर्मुक्तं व्यापिनं प्रकृतेः परं नमस्यामि जगन्नाथम् ईश्वरं सुखदं प्रभुम् अनन्तं पुण्डरीकाक्षं भक्तानुग्रहकारकं भवबन्धविनाशाय नमामि पुरुषोत्तमं भक्ताभीष्टप्रदातारं दयानिधिमनोत्तमं संसारार्णवतारं तं वन्दे विष्णुं सनातनं यस्य स्मरणमात्रेण पापसङ्घः प्रणश्यति शान्तिर्भवति लोकेषु तं वन्दे गरुडध्वजं लक्ष्मीकान्तं जगन्नाथं राधिकारमणं हरिम् आनन्दरूपिणं देवं नमामि मधुसूदनं पुरुषोत्तममासेतु स्तोत्रमेतत् पठेन्नरः धर्मार्थकाममोक्षाश्च लभन्ते नात्र संशयः इदं पुण्यतमं स्तोत्रं धर्मराजेन भाषितं यः शृणोति सदा भक्त्या विष्णुलोकं स गच्छति। श्रीब्रह्मपुराणे धर्मराजकृतं पुरुषोत्तमस्तोत्रं पुरुषोत्तमार्पणमस्तु।